व्युत्पत्तिशब्दानां तथा अव्युत्पत्तिशब्दानां च स्वीकरणं कृतवान्। परन्तु केचन सर्वे शब्दाः धातुजाः इति वदन्ति। सर्वं धातुजमाः शकटस्य च तोकम् इति यास्कमहर्षिः वदति। शकटस्य च तोकम् इत्युक्तौ शाकटायनः, तोकमित्यस्य अपत्यमित्यर्थः, अतः शकटस्य अपत्यं शाकटायनः। शाकटायनस्य पक्षे सर्वे शब्दाः धातुजाः एव। प्रायशः निरुक्तकारः अपि तमेव पक्षम् अवलम्बते। अतः यथा कथञ्चित् शब्दस्य धातुमूलकतया निर्वचनं वक्तव्यम्। अतः विद्यमान व्याकरणशास्त्ररीत्या यदि कस्यचित् शब्दस्य व्युत्पत्तिं वक्तुं यदि नैव शक्नुमः तदानीं तत्र वृत्तिसामान्यं स्वीकृत्य वक्तव्यः। तदपि यदि न लभ्यते तदानीं तृतीयः पक्षः उक्तः। यत्र व्याकरणेन वृत्तिसामान्येन वा वक्तुं न शक्यते तत्र अविद्यमाने सामान्येपि अक्षरवर्णसामान्या निर्ब्रूयात् न त्वेव निर्ब्रूयात् न संस्कारमाद्रियेत। केवलं व्याकरणरीत्या अवश्यं शब्दसंस्कारः भवेत् इति न चिन्तनीयं। यं कमपि पदं, यं कमपि शब्दं निर्वचनेन विना न त्यजतु। नाम सर्वोऽपि शब्दः यथा कथञ्चित् निर्वक्तव्य एव इति तस्य अभिप्रायः। अतः तत्र व्याकरणशास्त्रसम्मतिः न स्यात्, किञ्च वृत्तिसामान्यमपि न स्यात्। तदानीं किं कर्तव्यम् इति चेत् शब्दसामान्यं स्वीकरोतु इति वदति। यथा ह्रियते हिरण्यमिति शब्दः, तत्र हिरण्यशब्दस्य व्याकरणरीत्या निष्पत्तिः नास्ति। यङ्कमपि धातुं स्वीकृत्य वक्तुमपि तत्र वृत्तिसामान्यं नास्ति। अतः शब्दसाम्यं स्वीकृत्य निर्वचनं कर्तव्यमिति वदति। हिरण्यम् इत्यत्र वदति ह्रियते आयम्यमानमिति, ह्रियते जनात् जनमिति, हितरमणं भवतीति वा हिरण्यम्। तत्र हकार रेभ श्रवणं, णकारस्य श्रवणं दृश्यते। अतः ह्रियते आयम्यमानमिति हिरण्यम् इति, अथवा हितरमणं हिरण्यं, हितरमणं हिरण्यम् इति भवति इति। एवं रीत्या तत्र शब्दे विद्यमानवर्णानां साम्येन निर्वचनं वक्तव्यम् इति तस्य अभिप्रायः। किञ्च केषाञ्चित् पदानां निरुक्तिः तत्तत् देशव्यवहाररीत्या प्रसिद्धिरीत्या निर्वचनं वक्तव्यम् इत्यपि वदति। नाम एकस्यैव धातोः कस्मिंश्चित् प्रदेशे तिङन्तप्रयोगः भवति, कस्मिंश्चित् प्रयोगे सुबन्तप्रयोगो भवति। नाम धातोः निष्पन्नं कृदन्तं
कृदन्तात् तु सुबुत्पत्तौ सुबन्तं भवति, अतः कृदन्तप्रयोगः भवति इति चिन्तयन्तु। क्वचित् तिङन्तप्रयोगे अर्थः अन्यथा भवति, तस्यैव धातोः कृदन्तप्रयोगे अर्थः अन्यः भवति। तत्र उदाहरणतया शवतिः गतिकर्मा कंबोजेषु, शवति शवगतौ इति धातुः, शवति शवं, शवति इति तिङन्तप्रयोगे गच्छति इत्यर्थः अस्ति। नाम तिङन्तप्रयोगे सति गच्छति इति अर्थः तत्प्रान्ते तद्देशीये प्रसिद्धिः। क्वचित् अन्यत्र शवशब्दस्य सः अर्थः नास्ति, अन्यः विलक्षणः अर्थः अस्ति, अतः तदपि स्वीकरणीयं। नाम तत्तत् देशीय व्यवहारे शब्दस्य यः अर्थः वर्तते तदानुगुण्येन निर्वचनं वक्तव्यम् इति वदति। एवं रीत्या दा धातुः उच्यते। दाति दात्रं, दाति तत्र इत्यस्य लुनाति लुञ् छेदने लुनाति इत्यर्थः। दाति इति तिङन्तप्रयोगे तत्र छिनत्ति इत्यर्थः भवति। तदेव क्वचित् अन्यत्र दात्रम् उदीच्य दात्रमिति प्रयोगः, नाम तत्र तिङन्तप्रयोगः नास्ति। एवं रीत्या तत्तत् देशे प्रसिद्ध अर्थम् अनुसृत्य शब्दानां व्युत्पत्तिरपि वक्तव्या इति तस्य अभिप्रायः। किञ्च यास्कमहर्षिः पदानां व्युत्पत्तिविषये नाम आख्यात उपसर्ग निपाताश्च इति पदजातं चतुर्विधम् इत्युक्तं। तत्र भावप्रधानमाख्यातं सत्वप्रधानानि नामानि, यत्रोभे तत्र भावप्रधाने भवतः इत्युक्तम्। तिङन्तं भावप्रधानम् आख्यातं नाम क्रियाप्रधानं, नामानि सत्वप्रधानानि नामानि नाम द्रव्यप्रधानानि। वाक्ये नाम्नां तथा नामपदानां तथा क्रियापदस्य च प्रयोगः भवति। साधारणतया एकस्मिन् वाक्ये क्रियापदम् एकमेव भवति, नामपदानि बहूनि भवन्ति। तत्र कस्य प्राधान्यम् इत्युक्ते तत्र तिङन्तस्यैव आख्यातार्थस्यैव प्राधान्यम् इति वदति। किञ्च तत्र लोके विद्यमानानां वस्तूनां नामपदानि कथं व्युत्पन्नानि, नाम गच्छति गौः इत्युच्यते, इतरे प्राणिनः अपि गच्छन्ति खलु, तर्हि गौः इत्यनेन केवलं गच्छति इति गौः इति एकस्यैव व्यवहारः कथं युज्यते?
किंच एकः एव मानवः अनेकाः क्रियाः करोति, तदानीं क्रियां स्वीकृत्य तस्य नामकरणं कथम् इति प्रश्नः तत्र आगतः। तदानीं तस्य समाधानतया किमुक्तं, यत् तक्षकः इति वदामः, तस्य प्रधानक्रिया तक्षणं, नाम तेन सह जीवति। अतः यद्यपि बहुषु क्रियासु क्रियमानासु सत्सु एका क्रिया प्राधान्येन क्रियते, अतः तदनुरोधेन तस्य नाम आगतम्। एवं रीत्या क्रियाप्राधान्यं स्वीकृत्य नामपदव्युत्पत्तिः वक्तव्या इत्युक्तम्। किंच यास्कमहर्षिः वैदिकपदानाम् आध्यात्मिकतया आधिभौतिकतया अधियज्ञतया व्याख्यानं करोति। क्वचित् क्वचित् ऐतिहासिकमपि अर्थं वदति। लोके अदितिः इति वर्तते। अदितिः, अदितेः अपत्यम् आदित्यः इति वदामः। अदितिः नाम न दितिः, अदितिः। दितिः इति शब्दः खण्डने इति धातोः तिप्रचये दितिः इति रूपं भवति। न दितिः अदितिः इति। तत्र तद्व्याख्याने आदत्ते ज्योतिषां भासम् आदत्ते रसान् रश्मिभिः इत्युक्तवान्। अदितेः अपत्यम् आदित्यः, आदत्ते ज्योतिषां भासम् इत्यर्थः। आदत्ते रसान् रश्मिभिः इत्यर्थश्च प्रत्यक्षतया विद्यमाने सूर्ये उपपद्यते, अतः आदित्यः सूर्यः इत्यर्थं स्वीकर्तुं शक्यते। परन्तु अदितिः इति अदितेः आपत्यम् आदित्यः, तत्र ऐतिहासिकः अपि अर्थः स्वीकर्तुं शक्यते। अत्र व्याख्याने आदत्ते इति व्याख्यातं, नाम आङ्पूर्वकदाधातोः रूपं निष्पन्नमासीत् तत्र। परन्तु वस्तुतः दाधातोः प्रत्यये दितिः इति रूपं न भवति। दो अवखण्डने इति धातोः स्त्रियां तिन् प्रत्यये दितिः इति रूपं भवति। अतः अत्र अदितिः इति रूपनिष्पत्तौ अर्थस्वीकारेण आदत्ते रसान् रश्मिभिः इति अर्थस्वीकारेण दाधातुः स्वीकृतः। यदा ऐतिहासिकः अर्थः स्वीक्रियते तदानीं दो अवखण्डने इति धातुः स्वीकृतः। एवं रीत्या तत्र अर्थद्वयस्यापि उपपत्तिः सूचिता। क्वचित् क्वचित् केवलं वैदिकशब्दानामेव न
लौकिकशब्दानामपि अर्थं प्रतिपादयति। एवं निघण्टुकाण्डे नैगमकाण्डे तत्र निघण्टौ विद्यमानानां पदानां व्युत्पत्तिः प्रदर्शिता अस्ति। दैवतकाण्डे देवतानां कस्मिन् मन्त्रे का देवता इति विषये चर्चा कृता। यास्कमहर्षेः अभिप्राये त्रिविधाः देवताः अंतरिक्षदेवताः, द्युलोकदेवताः, भूलोकदेवताः एवं रीत्या त्रिविधाः एव देवताः वर्तन्ते इति तस्य अभिप्रायः। एवं 12 अध्यायेषु वैदिकपदानां निर्वचनं, वैदिकमन्त्राणां तत्र देवतानां क्वचित् सन्देहे सति तत्र निरूपणं कृतम्। अस्मिन् सन्दर्भे इतरशास्त्र उपकारकाः विषयाः प्रस्ताविताः बहवः सन्ति। किञ्च परिशिष्टमिति अध्यायद्वयं वर्तते। तत्र जीवस्य ऊर्ध्वगमन विधानं सर्वमपि वर्णितमस्ति। अतः वेदाध्ययनपराणां वेदार्थजिज्ञासूनां निरुक्तस्य अध्ययनम् अवश्यम् आवश्यकं भवति इत्युक्त्वा वेदांगेषु निरुक्तस्य महत्त्वं बहु अस्ति इति उक्त्वा एतादृश अवकाशं कल्पितवतां श्रीमतां संस्कृतभारती कार्यकर्तॄणां सर्वेषां कृतज्ञतां प्रकटयामि। शुभं भूयात्। स्वस्ति।